अथ पञ्चदश सर्गः। मेधावी तु ततो ध्यात्वा सकिञ्चिदिदमुत्तरम् लब्धसंज्ञस्ततस्तन्तु वेदज्ञो नृपमब्रवीत्। इष्टिं तेऽहं करिष्यामि पुत्रेयां पुत्रकारणात्। अथर्वशिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः ततः प्राक्रमदिष्टिं तां पुत्रीयां पुत्रकारणात्। जुहाव च अग्नौ तेजस्वी मन्त्रदृष्टेन कर्मणा ततो देवा स गन्धर्वाः सिद्धाश्च परमर्षयः। भागप्रतिग्रहार्थं वै समवेता यथाविधि समेत्य यथा न्यायम् तस्मिन् सदसि देवताः। अब्रुवन् लोककर्तारं ब्रह्माणं वचनं महत्। भगवन्स्त्वत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्यात्। शासितुं तं न शक्नुमः त्वया तस्मै वरो दत्तः। प्रीतेन भगवन् पुरा मानयन्तश्च तन्नित्यम् सर्वं तस्य क्षमामहे। उद्वेजयति लोकां स्त्रीन् उच्छ्रितान् द्वेष्टि दुर्मतिः। शक्रं त्रिदश राजानम् प्रदर्शयितुमिच्छति। ऋषीन् यक्षान् स गन्धर्वान् असुरान् ब्राह्मणांस्तथा अतिक्रामति दुर्धर्षो परदानेन मोहितः। नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः। चलोर्मिमालीतं दृष्ट्वा समुद्रोऽपि न कम्पति। तन्महन्नो भयं तस्मात् राक्षसाद्घोरदर्शनात्। वधार्थं तस्य भगवन् उपायं कर्तुमर्हसि। एवमुक्तः स
सुरैः चिन्तयित्वा ततो ब्रवीत् हन्तायं विदितस्तस्य वधोपायो दुरात्मनः तेन गन्धर्वयक्षाणां देवदानवरक्षसाम् अवध्योऽस्मीति वा गुप्ता तथेत्युक्तं च तन्मया नाकीर्तयदवज्ञानात् तद्रक्षो मानुषान् प्रति तस्मान् समानुषाद्वध्यो मृत्युर्नान्योऽस्य विद्यते श्रुत्वा प्रियं वाक्यं ब्रह्मणा समुदाहृतम् सर्वे महर्षयो देवाः प्रहृष्टास्ते भवंस्तदा एतस्मिन्नन्तरे विष्णुः उपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः ब्रह्मणा च समागम्य तत्र तस्थौ समाहितः ब्रुवन् सुराः सर्वे समभिष्टूय सन्नताः त्वां नियोक्ष्यामहे विष्णो लोकानां हितकाम्यया राज्ञो दशरथस्य त्वम् अयोध्याधिपतेः प्रभोः धर्मज्ञस्य वदान्यस्य महर्षिसमतेजसः तस्य भार्या सुतिसृषु ह्रीश्रीकीर्त्युपमासु च विष्णोपुत्रत्वमागच्छ कृत्वात्मानं चतुर्विधम् तत्र त्वं मानुषो भूत्वा प्रवृद्धं लोककण्टकम् अवध्यं दैवतैर्विष्णो समरे जहि रावणम् स हि देवांश्च गन्धर्वान् सिद्धांश्च मुनिसत्तमान् राक्षसो रावणो मूर्खो वीर्योत्सेकेन बाधते ऋषयश्च ततस्तेन गन्धर्वाप्सरसस्तथा क्रीडन्तो नन्दनवने क्रूरेण किल हिंसिताः वधार्थं वयमायाताः तस्य वै मुनिभिः सह सिद्धगन्धर्वयक्षाश्च ततस्त्वां शरणं गताः
ಸ್ವಂ ಗತಿಃ ಪರಮಾ ದೇವಾ ಸರ್ವೇಷಾನ್ ಪರಂತಪ ವಧಾಯ ದೇವಶತ್ರೂಣಾಂ ನೃಣಾಂ ಲೋಕೆ ಮನಃ ಕುರು. ಮುಕ್ತಸ್ತು ದೇವೇಶೋ ವಿಷ್ಣುಸ್ತ್ರಿದಶ ಪುಂಗವಃ ಪಿತಾಮಹ ಪುರೋಗಾಂಸ್ತಾನ್ ಸರ್ವಲೋಕ ನಮಸ್ಕೃತಃ ಅಬ್ರವೀತ್ರಿದಶಾನ್ ಸರ್ವಾನ್ ಸಮೇತಾನ್ ಧರ್ಮ ಸಂಹಿತಾನ್ ಭಯಂ ತ್ಯಜತ ಭದ್ರಂ ವೋ ಹಿತಾರ್ಥಂ ಯುಧಿ ರಾವಣಂ ಸಪುತ್ರ ಪೌತ್ರಂ ಸಾಮಾತ್ಯಂ ಸಮಿತ್ರ ಜ್ಞಾತಿ ಬಾಂಧವಂ ಹತ್ವಾ ಕ್ರೂರಂ ದುರಾತ್ಮಾನಂ ದೇವರ್ಷೀಣಾಂ ಭಯಾವಹಂ ದಶವರ್ಷಸಹಸ್ರಾಣಿ ದಶವರ್ಷಶತಾನಿ ಚ ವತ್ಸ್ಯಾಮಿ ಮಾನುಷೇ ಲೋಕೇ ಪಾಲಯನ್ ಪೃಥಿವೀಮಿಮಾಂ ಏವಂ ದತ್ವಾ ವರಂ ದೇವೋ ದೇವಾನಾಂ ವಿಷ್ಣುರಾತ್ಮವಾನ್ ಮಾನುಷೇ ಚಿಂತಯಾಮಾಸ ಜನ್ಮಭೂಮಿ ಮಥಾತ್ಮನಃ ತತಃ ಪದ್ಮಪಲಾಸಾಕ್ಷಃ ಕೃತ್ವಾತ್ಮಾನಂ ಚತುರ್ವಿಧಂ ಪಿತರಂ ರೋಚಯಾಮಾಸ ತಥಾ ದಶರಥನ್ ರೂಪಂ ತದಾ ದೇವರ್ಷಿ ಗಂಧರ್ವಾಃ ಸರುದ್ರಸಾಪ್ಸರೋಗಣಾಃ ಸ್ತುತಿಭಿರ್ದಿವ್ಯರೂಪಾಭಿಃ ತುಷ್ಟುವುರ್ಮಧುಸೂದನಂ ತಮುದ್ಧತಂ ರಾವಣಮುಗ್ರತೇಜಸಂ ಪ್ರವೃದ್ಧದರ್ಪಂ ತ್ರಿದಶೇಶ್ವರ ದ್ವಿಷಂ ವಿರಾವಣಂ ಸಾಧು ತಪಸ್ವಿ ಕಂಟಕಂ ತಪಸ್ವಿನಾಮುದ್ಧರತಂ ಭಯಾವಹಂ ತಮೇವ ಹತ್ವಾ ಸಬಲಂ ಸಬಾಂಧವಂ ವಿರಾವಣಂ ರಾವಣಮಗ್ರ್ಯಪೌರುಷಂ ಸ್ವಲೋಕಮಾಗಚ್ಛ ಗತಜ್ವರಶ್ಚಿರಂ ಸುರೇಂದ್ರಗುಪ್ತಂ ಗತದೋಷಕಲ್ಮಷಂ ಇತ್ಯಾರ್ಷೇ ಶ್ರೀಮದ್ ರಾಮಾಯಣೇ ವಾಲ್ಮೀಕಿಯಾದಿ ಕಾವ್ಯೇ ಬಾಲಕಾಂಡೇ ಪಂಚದಶ ಸರ್ಗಃ.